सर्वोपनिषतो गावो दुग्ध गोपालनन्दनः पार्थो वत्ससुधीर्भोक्ता दुग्धं गीतामृतं महत्। स्टूडेंट्स ऑफ वासुदेव क्रिया योगा आर चैंटिंग द सेकेंड चैप्टर ऑफ भगवद गीता नेम्ड एज सांख्य योगा। सांख्या मीन्स नंबर, सांख्या मीन्स थरो एनालिसिस, सांख्या मीन्स नॉलेज। टू एनेबल स्टूडेंट्स टू लर्न चैंटिंग द सेकेंड चैप्टर ऑफ भगवद गीता वी हैव स्प्लिट दिस चैप्टर इंटू टू सेक्शंस। नाउ वी आर गोइंग टू रिकॉर्ड द हाफ ऑफ दिस चैप्टर अप टू श्लोका 36। अथ द्वितीयोऽध्यायः सांख्य योगः। उपपद्यते क्षुद्रं हृदय दौर्बल्यं त्यक्तो तिष्ठ परन्तप। उवाच कथं भीष्म अहं संख्ये द्रोणं च मधुसूदन इषुभिः प्रतियोत्स्यामि पूजार्हा हरिसूदन। महानुभावान् श्रेयो भोक्तुं भैष्यमपि अलोके हत्वार्थकामास्तु गुरुन्निहैव भुञ्जीय भोगान् रुधिर प्रदिग्धान्। न चैतद्विद्मः कतरन्नो गरीयः यद्वा जयेम यदि वा नो जयेयुः यानेव जिजीविषामः देव स्थिताः प्रमुखे धार्तराष्ट्राः। कार्पण्यदोषो पहत स्वभावा पृच्छामि त्वां धर्म असम्मूढचेताः यत् श्रेयस्यानिश्चितं ब्रूहि तन्मे शिष्यस्ते अहं शादिमां त्वां प्रपन्नम्। न हि प्रपश्यामि ममापनुद्यात् यच्चोकमुच्चोषणमिन्द्रियाणाम् अवाप्य भूमावसपद्ममृद्धं राज्यं सुराणामपि चाधिपत्यम्। संजय उवाच एवमुक्त्वा ऋषिकेशं दृढाकेश परन्तप नयोत्स्या इति गोविन्दा मुक्त्वा तूष्णीं बभूवः। तमुवाच ऋषिकेशा प्रहसन्निव भारता सेनयोरुभयोर्मध्ये हे भगवानुवाच अशोच्यान्यशोचस्त्वं प्रज्ञावादांश भाषसे गदासो न अगदासोश्च
नानु शोचन्ति पण्डिताः त्वेवाहं जातु नासं न त्वं नेमि जनाधिपाः न चैव न भविष्याम सर्वे वयम् तत्परम् देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा तथा देहान्तरप्राप्ति धीरस्तत्र न मुह्यति मात्रा स्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखदाः आगमापायिनो अनित्या स्तां तितिक्ष्वस्व भारत यं हि न वियत्तयन्ते ते पुरुषं पुरुषर्षभा समदुःखसुखं धीरं सो अमृतत्वाय कल्पते नासतो विद्यते भावो नाभावो विद्यते सतः उभयोरपि दृष्टोऽन्तः त्वनयोस्तत्त्वदर्शिभिः अविनाशी तु तद्विद्धि येन सर्वम् इदं ततं विनाशमव्ययस्यास्य नाकर्षित् कर्तुमर्हति अन्तवन्त इमे देहा नित्यस्योक्ता शरीरिणः अनाशिनो अप्रमेयस्य तस्मात् युध्यस्व भारत य एनं वेत्ति हन्तारं यश्चैनं मन्यते हतम् उभौ तौ नाविजानीतो नायं हन्ति न हन्यते न जायते म्रियते वा कदाचिन् नायं भूत्वा भविता वा न भूयः अजो नित्य शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे वेदा विनाशिनं नित्यं ययेनमजमव्ययम् कथं स पुरुषः पार्थ कं घातयति हन्तिकम् वासांसि जीर्णानि यथा विहाय न वा निगृह्णाति न रूपराणि तथा शरीराणि विहाय जीर्णानि अन्यानि संयाति न वानि देहे नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लेदयन्त्यापो न शोषयति मारुतः अच्चेत्यो अयम् अदाह्यो अयम् अक्लेद्यो अशोष्य एव च नित्यः सर्वगतस्थाणोरचलोऽयं सनातनः अव्यक्तो अयम् अचिन्त्यो अयम् अविकार्यो अयम् उच्यते तस्मादेवं विदित्वैनं नानुशोचितुमर्हसि अथ चैनं नित्यजातं नित्यं वा मन्यसे मृतं तथापि त्वं महाबाहो नैनं शोचितुमर्हसि तस्य हि ध्रुवो मृत्युः ध्रुवं जन्म मृतस्य च तस्मादपरिहार्येऽर्थे न त्वं शोचितुमर्हसि अव्यक्ताधीनि भूतानि व्यक्तमध्यानि भारत अव्यक्तनिधनान्यैव तत्र का परिदेवना आश्चर्यवत् पश्यति कश्चिदेन माश्चर्यमद्वदति तथैव चान्यः आश्चर्यमश्चैनमन्यः शृणोति श्रुत्वाप्येनं वेदन चैव कश्चित् देहि नित्यम् अवत्योऽयम्
देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुम् अर्हसि स्वधर्ममपि चावेक्ष्य न विकम्पितुमर्हसि धर्म्यादि युद्धश्रेयोऽन्य क्षत्रियस्य न विद्यते यदृच्छाया चोपपन्नम् स्वर्गाद्वारम् उपावृतम् सुखिन क्षत्रिया पार्थ लभन्ते युद्धमीदृशम् अत चेत्व इमं धर्म्याम् संग्रामं न करिष्यसि तत स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि अकीर्तिं चापि भूतानि कथयिष्यन्ति देव्ययां संभावितस्य चाकीर्ति मरणादतिरिच्यते त्वया द्रणादुपरतं वंश्यन्ते त्वा महारथाः येषां चत्वं बहुमतो भूत्वा यशसि लाघवम् वज्रवदं शत्रुन् नदिष्यन्ति तथा हृदयाः निन्दन्तस्तव सौहर्मत्यम् प्राप्स्यसि स्वर्गं जित्वा वा भोक्ष्यसे महीं तस्मात् उत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः